पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तः वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिंस्तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। सर्वेभ्यः महाशिवरात्रिपर्वदिनस्य शुभाशयाः। मम नाम शैलजा। अहम् अर्वैन् संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। महादेवः शिवः अस्मान् सर्वान् पातु इति सम्प्रार्थ्य महाशिवरात्रिम् उद्दिश्य आयोजिते अद्यतनविशेषकार्यक्रमे भवतां सर्वेषां हार्दं स्वागतं व्याहरामि। आदौ अहम् एट्लान्टा संस्कृतकेन्द्रस्य कार्यकर्त्रीं श्यामला भगिनीम् एकं गीतं गातुम् आह्वयामि। नमो नमः। ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः। पार्वतीपतिं प्रणौमि सततं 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 आश्रितजनमन्दारं शशिधरं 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 पार्वतीपतिं प्रणौमि सततम्। पर्वतराजनुतपदाम्बुजं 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 भद्रप्रद कैलासविलासं पर्वतराजनुतपदाम्बुजं भद्रप्रद कैलासविलासं पर्वतराजनुतपदाम्बुजं भद्रप्रद कैलासविलासं गर्वितत्रिपुरादिहरचतुरम् गर्वितत्रिपुरादिहरचतुरं गुरुवन्दितशिवशङ्करं गर्वितत्रिपुरादिहरचतुरं गुरुवन्दितशिवशङ्करं पार्वतीपतिं प्रणौमि सततम् आश्रितजनमन्दारं शशिधरं पार्वतीपतिं प्रणौमि
सततम्। धन्यवादः श्यामला भगिनी। अग्रे अद्यतनभाषणकार्यक्रमस्य वक्तुः परिचयं कारयितुं फ्रीमौण्ट् संस्कृतकेन्द्रस्य बालशिक्षणसंयोजकं निखिलमहोदयं निवेदयामि। नमो नमः। अधुना अहं महता आनन्देन अद्यतनभाषणकारस्य परिचयं कारयामि। श्रीमान् वेम्पटी कुटुम्बशास्त्री महोदयः आन्ध्रप्रदेशे प्राप्तजन्मः तिरुपतिस्थे श्रीवेङ्कटेश्वरवेदपाठशालायां ऋग्वेदाध्ययनं समाप्य आन्ध्रविश्वविद्यालयतः विद्याप्रवीणपदवीं, मद्रास् विश्वविद्यालये शिरोमणिपदवीं च प्राप्तवान्। ततः परं नवदेहल्यां राष्ट्रियसंस्कृतसंस्थानतः विद्यावारिधिपदवीं प्राप्तवान्। भिन्नेषु नगरेषु बहुषु महाविद्यालयेषु अध्यापकत्वेन कार्यरतः आसीत् महोदयः। 2003 नवदेहल्यां राष्ट्रियसंस्कृतसंस्थानस्य प्रथम उपकुलपतिरूपेण नियुक्तः आसीत्। ततः परं वाराणस्यां सम्पूर्णानन्दविश्वविद्यालये, वेरावल् नगरे श्री सोमनाथ संस्कृत विश्वविद्यालये च उपकुलपतित्वेन कार्यम् अकरोत् महोदयः। पुण्यपत्तने भण्डारकर प्राच्यविद्या संशोधनमन्दिरे अपि च इन्फोसिस् फाउण्डेशन् अध्ययनपीठे केभ्यचित् वर्षेभ्यः शोधकार्यम् अकरोत् महोदय। अद्यत्वे दायित्वद्वयं युगपत् साधयन् अस्ति महोदय। प्रथमं तु भारतशासनस्य शिक्षामन्त्रालयान्तर्गत भारतीय दार्शनिक अनुसंधान परिषद द्वारा राष्ट्रीय अध्येतारूपेण नियुक्तः अस्ति। नेशनल फेलो, इंडियन काउंसिल फॉर फिलोसॉफिकल रिसर्च, मिनिस्ट्री ऑफ एचआरडी, गवर्नमेंट ऑफ इंडिया। द्वितीयमित्तावत् तमिलनाडुराज्ये काञ्चीपुरस्थस्य श्री चन्द्रशेखरेन्द्र सरस्वती विश्वमहाविद्यालयस्य कुलाधिपतित्वेन कार्यरतः। अनेकाभिः संस्थाभिः सभाजितः अस्ति महोदयः। मठाधिपतिभिः प्रकीर्तितः च। बहूनां पुस्तकानाम् अपि च शोधपत्राणां लेखनं सम्पादनं च कृतं महोदयेन। विविधदेशेषु संस्कृतकार्यक्रमेषु सञ्चालकत्वेन भागम् ऊढवान् अस्ति महोदयः। महोदयस्य वैशिष्ट्यम् अद्वैतवेदान्ते, दर्शनशास्त्रेषु, काव्येषु च प्रख्यातमस्ति। महोदयः सरलभाषणशैल्या सर्वविधछात्रान् उत्तमरीत्या पाठयति इति वयं सर्वे अपि जानीमः एव। अस्माकं सौभाग्यं यत् महोदयः संस्कृतकविगोचरः शिवः इत्यस्मिन् विषये अस्मान् बोधयितुम् अद्य समागतः। अधुना स्वस्य भाषणस्य आरम्भः क्रियताम् इति सादरं प्रार्थये। स्वागतं महोदयः। श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। तारानायकशेखराय जगदाधाराय धाराधर छायाधारक कंधराय गिरिजा संगैक शृंगारिणे नद्याशेखरिणे दृशा नागैः कङ्कणिने नगेन गृहिणे नाथाय
नाथाय सेयम् नगेन गृहिणे नाथाय सेयम् नतिः। सुहृदः, संस्कृत कविता प्रपंचे शिवतत्त्वमधिकृत्य किञ्चित् वक्तुं संस्कृत भारती विदेश विभागः मां प्रार्थितवान् अस्ति। शिवतत्त्वम् अतीव दुरूहं दुर्ज्ञेयं मनसापि अचिन्त्यं वर्तते। संस्कृतकवीनां प्रतिभा तु असीमिता वर्तते। अतः एतद्विषये बहु वक्तुः सामर्थ्यमपि बहु अपेक्षितं वर्तते। तथापि तत् अपर्याप्तं भवति। क्वचित् एतदुक्तम्, असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरुशाखा लेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं नयाति इति पुष्पदन्तकृतशिवं महिम्नः स्तोत्रे अद्भुतः एकः श्लोको वर्तते। असौ अतिशयार्थं न प्रकटयति। भगवतः तत्त्वं तादृशमेव मनोवाचाम् अगम्यं तत्त्वं वर्तते। तथापि कवयः ईषदीषत् स्वभावना अनुरूपं तस्यैव तत्त्वस्य साक्षात्कारार्थं प्रयत्नशीला भवन्ति। तत्र असौ श्लोकः किं वदति? असितगिरिसमं स्यात् कज्जलं। लेखनार्थम् एकं पत्रम् अपेक्षितम्, एका लेखनी अपेक्षिता। तस्यां किञ्चित् लेखन सामग्री द्रवद्रव्य रूपा अपेक्षिता। कश्चन लेखकः स्यात्, तदानीमेव लेखनमिति क्रिया सिद्ध्यति। नाम एतत् सामग्री प्रतिक्रियं सामग्री भेदो भवति, लेखन क्रियां प्रति एषा सामग्री भवति। तत्र भगवतः नाम्नां महिम्नः प्रपञ्चनार्थं यदि लेखनं करणीयं, भगवत्तत्त्वं शिवतत्त्वं शिवमहिमा, तर्हि सामग्री कीदृशी स्यात् इति पुष्पदन्तः कथयति। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे। समुद्रसदृशे एकस्मिन् महापात्रे हिमालयसदृशम् एकम् इंक् पाट् इति कथयामः खलु। नाम इंक् स्थापयितुं, लेखनसामग्रीं द्रवद्रव्यं स्थापयितुं किञ्चित् वस्तुविशेषरूपं तत् हिमालय समकायं स्यात्। तर्हि लेखनी का इत्युक्ते सुरतरु वरशाखा लेखनी। नाम कल्पवृक्षस्य प्रधानशाखा या वर्तते तया निर्मिता यदि शाखा स्यात्, तर्हि कुत्र लेखनस्य आधारभूतं किं? पत्रमुर्वी। भूमिरेव पत्रं स्यात्, समग्रा भूमिः, न केवलं यूएस्, न केवलं भारतम्, अपि तु समग्रा भूमिः पत्रं। लेखनी तु सुरवरु तरुशाखा। तत्र मध्ये मध्ये मशी मध्ये तस्य आर्द्रता संपादनार्थं महासमुद्रे विद्यमान हिमालय आकार सदृशाकारं किञ्चित् पात्रं
यदेवम् इदं स्यात् तर्हि लेखकः कः? तादृशलेखनीं स्वीकृत्य तादृशलेखाधारभूते पत्रे लेखिता कः? कस्य सामर्थ्यं वर्तते? न तु मम च अस्माकं च। तर्हि लिखति यदि गृहीत्वा शारदा, साक्षात् शारदा यदि तां लेखनीं स्वीकृत्य सर्वकालं लिखति, न केवलं 15 निमेषान् यावत्, न केवलं 1 hour अथवा न केवलं घण्टात्रयम्, अपि तु सर्वकालं लिखति, तदपि तव गुणानाम् ईश पारं न याति। तव गुणानां यत् लांग लिस्ट वर्तते, नाम गुणसम्पत्तिः या वर्तते महती सुमहती, तां समग्रामपि गुणसम्पत्तिं पूरयितुं सा शारदा अपि अस्यामप्यवस्थायां न शक्नोति इति किञ्चित् अतिशयितमेव कथयति, परन्तु तत्त्वं तदेव। अस्माकं भारतीयसंस्कृतौ शिवतत्त्वं भवतु, नामानि भिन्नानि वर्तन्ते, तत्त्वं तु एकमेव। इदं सर्वदा मनसि धर्तव्यम्। अस्माकं मूलभूतं तत्त्वं तु जगज्जन्म स्थिति हेतुभूतं शुद्धं बुद्धं मुक्तं च यत् चैतन्यं, निर्विशेष चैतन्यं, तदेव तत्त्वं, तदेव एकं वस्तु। तद्वस्तु अतिरिक्तं सर्वम् अपि माया कल्पितमेव। तत् वस्तु नास्ति, अवस्तु वर्तते। वस्तु अवस्तु इति द्वेधा समग्र प्रपञ्चस्य विभागः। तत्र वस्तु एकमेव, अवस्तु तु असंख्येयं वर्तते। तर्हि अत्र विष्णुस्तुतिर्भवतु, शिवस्तुतिर्भवतु, मातुः स्तुतिर्भवतु, गणेशस्य भवतु, अन्ततो गत्वा तदीयं पारमार्थिकं तत्त्वं तु एतादृशमेव भारतीयसंस्कृतौ विभाव्यते। वयं यदि जागरूकतया स्तोत्राणां परिशीलनं कुर्मः, अनुसन्धानं कुर्मः, सहस्रनामादि एकैकदेवतायाः सहस्रनामानि भवन्ति, तानि सर्वाणि यदि वयं जागरूकतया विश्लिष्य विभज्य अवगच्छामः, इदमेव तत्र तत्त्वं तत् प्रतिभाति। सर्वात्मकत्वं, जगद्रूपं यत् तत्त्वं, विराट् रूपं यत् तत्त्वं, तदेव सर्वस्यापि देवतायाः वर्तते। अतः यद्यपि वयं बहुदेवता उपासकाः, अन्ततो गत्वा देवता एकैव अस्माभिः उपास्यते, भिन्न नाम रूपद्वारा। अतएव सर्वदेव नमस्कारः केशवं प्रति गच्छति इति वयं सर्वं प्रतिदिनमपि अनुसन्धानं कुर्मः। इत्युक्ते भारतीयसंस्कृतौ जगन्मूलतत्त्वविषये स्पष्टकल्पना वर्तते। तच्च मूलकारणं चेतनात्मकं, तच्च शुद्धं निर्विशेषं निर्गुणं निष्क्रियं निराकारम् एव तत्त्वं वर्तते। तत्तत्त्वं माया शबलितं सत् भिन्न भिन्न प्रयोजन सिद्ध्यर्थं, भिन्न भिन्न उपासनानां सिद्ध्यर्थं भिन्न भिन्न आकाराणि विग्रहांश्च प्राप्नोति। तत्र पौराणिककल्पनायां वेदेष्वपि वर्तते, जगज्जन्म स्थितिभङ्गहेतुत्वं तु वर्तते। अतः जन्म इति एकं, स्थिति इति एकं, भङ्गः नाशः इति एकम्, एवञ्च त्रीणि कार्याणि साधनीयानि। अतः तदेव मूलतत्त्वं त्रिविधरूपेण अस्माभिरुपास्यते। तत्र उत्पत्तिकारणभूतं तत्त्वं ब्रह्मनाम्ना, चतुर्मुखब्रह्म इति नाम्ना वयं वदामः। स्थितिकारणभूतं तत्त्वं यत् तत् महाविष्णु इति नाम्ना कथयामः। तथा संहाररूपं यत् कार्यं तत् कर्तृ यत् तत् परमेश्वर महेश्वर नाम्ना वयं कथयामः। अतः पुष्पदन्तः अत्र बहु सुन्दरं एकम् अस्माकं दृष्टिं तत्र ददाति। भगवतः महिमा कियद्व्यापी वर्तते। तर्हि अस्मदादीनां यत्किञ्चित् कथनं तत्र तदपि वस्तुतः महिम्नः स्तोत्रे एकैकस्तोत्रमपि अतीव गम्भीरं वर्तते। अहं केवलं क्वचित् उक्त्वा अनन्तरम् अन्यत्र गच्छामि। अत्र तिष्ठामि चेत्
प्रायः न केवलम् एकं दिनम् एकमासोऽपि अत्रैव यापयितुं शक्यते। महिम्नस्तोत्रमिति अत्यन्त शिव परं स्तोत्रम्, अति प्रौढम्, अत्यन्त विशदम्, अपि च भक्तिपूर्णं, कवित्वस्य पराकाष्ठा कवित्वस्य पराकाष्ठा वर्तते। अतीव स्तोत्रसाहित्ये विलक्षणमिदं स्तोत्रं सर्वैरपि अनुसन्धेयं, भवन्तस्तु जानन्त्येव। तत्र स एव कथयति, अतीतः पन्थानं तव च महिमा वाङ्मनसयोः, तव महिमा वाचाञ्च मनसश्च पन्थानम् अतिक्रम्य वर्तते। वस्तुतः भगवत्तत्त्वस्य शिवतत्त्वस्य यः महिमा सः न वाचा प्रकटयितुं शक्यते, वाचा इति तु अतीव दूरे, मनसापि चिन्तयितुं न शक्यते। यः महिमा मनसापि न चिन्तयितुं शक्यते स कथं वाचा प्रकटयितुं शक्येत? अतः सर्वत्र वाङ्मनसयोरतीतं भगवत्तत्त्वमिति कथयन्ति। शिवतत्त्वमपि तादृशमेव, अतीतः पन्थानं, पन्थानम् अतीतः नाम वाचः पन्थाः, मनसश्च पन्थाः, एतत् उभयपन्थानौ अतिक्रम्य वर्तते भवदीयः महिमा। अत एव अनन्तरं वदति, अतद्व्यावृत्या यं चकितमभिधत्ते श्रुतिरपि, अपौरुषेयभूता श्रुतिरपि चकितमभिधत्ते इति अत्यंत सुंदर प्रयोगं करोति भगवान् पुष्पदन्तः। गन्धर्वराजे इति प्रतीतिः, न तु सामान्य अस्मदादिकविः गन्धर्वकृतस्तोत्रमित्येव कथयन्ति। तस्य गरिमा तादृशः एव। चकितमभिधत्ते श्रुतिरपि इति इत्युक्ते यत् इन्द्रियजन्य ज्ञानेन अवगन्तुम् अयोग्यम् अशक्यं च वस्तु तद्वस्तु प्रकटयितुमेव वेदस्य आरम्भः, वेदस्य उत्पत्तिः, वेदस्य कार्यमेव तत्। श्रुतिर्नाम वेदसन्दर्भः। वेदस्तु अलौकिकमेव तत्त्वं प्रकटयितुम् आविष्कृतं वर्तते, सम्पन्नं वर्तते। तादृशश्रुतिरपि भगवतः तत्त्वं व्याख्यातुम् अशक्ता सत् किं करोति? भयेन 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 तत् प्रकटयितुं प्रवर्तते। चकितं भूत्वा भगवतः तत्त्वं शिवस्य तत्त्वं प्रकटयति इति कथयति। अतद्व्यावृत्या कथं चकितत्वं कथम् इत्युक्ते अत्र वेदान्तमर्यादा वर्तते। यत् निर्गुणं निष्क्रियं शान्तं निराकारं यत् शुद्धं तत्त्वं, तत्तत्त्वं वाङ्मनसयोरतीतं वर्तते। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वेदवाक्यं वर्तते। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति नाम यस्मात् परब्रह्मणः तत्त्वात् वाचः मनः अपि निवर्तते, न तु प्रवर्तते। तस्मिन् न प्रवर्तते, ततो निवर्तते। नाम तावत् दूरं गच्छति, समीपं गच्छति, सगुणं किञ्चित् रूपं प्रपञ्चयति, निर्गुणं रूपं प्रपञ्चयितुं तस्य शक्तिः नास्ति। कस्य? श्रुतेरपि शक्तिर्नास्ति। यदि श्रुतेरपि शक्तिर्नास्ति, श्रुतिरपि चकितरूपेण तर्हि कथं प्रकटयति? तर्हि वेदोऽपि न प्रकटयति, वयं तु प्रकटयितुं न समर्थाः। तर्हि तस्य साक्षात्कारार्थं कः उपायः इत्युक्ते वेद एव अन्यमुपायम् आश्रितवती। सः उपायः कः इत्युक्ते नेति नेति इति प्रक्रिया आरब्धा। नेति नेति इति प्रक्रिया इति अद्वैतवेदान्ते अतिविशिष्टम् एकं तत्त्वम्। ब्रह्म नाम किम् इति प्रश्ने इदं ब्रह्म इति निर्दिश्य, नाम वृक्षो नाम कः, वर्ल्ड ट्रेड सेंटर इत्युक्ते कः इत्युक्ते अंगुल्या निर्देष्टुं न शक्नुमः। अत्र आसीदिति वा, नो चेत् अंपैर् नाम किम् इत्युक्ते दर्शयितुं शक्नुमः, अंगुल्या निर्देष्टुं शक्नुमः। एवं परं ब्रह्म तत्त्वं वेदवाक्यैरपि निर्देष्टुं न शक्यते।
तर्हि किं करणीयं? यत् ब्रह्मेतरतत्त्वं तत् निर्देष्टुं शक्यम्। अवस्तुभूतं यद्यत् तत्त्वं तत्सर्वं निर्देष्टुं शक्यं वर्तते। अतः किं कुर्मः? वृक्षो न ब्रह्म, समुद्रो न ब्रह्म, पृथिवी न ब्रह्म, पंचभूतानि न ब्रह्म इति एतत् सर्वं ब्रह्म भिन्नम् इति बोधयति। तर्हि ब्रह्म किम् इत्युक्ते अनुभववेद्यं तत् वाचा न प्रकटयति। न नेति नेति इति प्रक्रिया इति। इदं न इदं न इदं न माया ब्रह्मणा, माया कार्याणि ब्रह्मणा, शरीरं ब्रह्मणा, इन्द्रियाणि ब्रह्मणा, पंचभूतानि ब्रह्मणा इति ब्रह्मेतर पदार्थानां व्यावृत्तिं कृत्वा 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 अवशिष्ट ब्रह्मतत्त्वं केवल अपरोक्षानुभवार्थं परित्यजति श्रुतिः इति नेति नेति प्रक्रिया इति वेदान्ते, अद्वैत वेदान्ते महती प्रक्रिया। अतः तमर्थं पुष्पदन्तः लिखति अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि। श्रुतिरपि यदि चकितं नाम इनडायरेक्टली बोधयति इत्युक्ते कोऽर्थः? डायरेक्टली बोधयितुं सामर्थ्यं नास्ति इत्यर्थः। अतः चकितमभिधत्ते। अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविध गुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः। अतः तादृशम् अति मनोवाचाम् अगोचरं यत् ब्रह्म तत्त्वं तदेव शिवतत्त्वं, तदेव विष्णुतत्त्वं, तदेव ब्रह्मतत्त्वं। विशिष्य शिवस्य अनुसंधाने शुद्धस्वरूपानुसंधानं शिवतत्त्वे विशेषः। शिवेतर देवतासु एतादृश उपासनं नास्ति, प्रायः नास्ति। शिवेतर सर्वदेवतोपासनं सगुणोपासनमेव। विष्णोरुपासनं नाम विष्णुः इत्युक्ते एव अलङ्कारप्रियो विष्णुः इति तस्य स्वरूपसामग्री विग्रहः, अपि च तत्कार्याणि अवताराः इत्यादि इत्यादि। माता शक्तिः इत्युक्ते तथैव। अतः सर्वदेवतानां सगुण सम्पत्तेः गरिमाधिक्यं वर्तते। वयं यदि किञ्चित् सूक्ष्मया दृष्ट्या परिशीलयामः अस्माकम् उपासनेष्वपि लोके अपि न तु शास्त्रे शिवतत्त्वे तु शुद्धता निर्गुणतायाः आधिक्यं भवति। पूर्णनिर्गुणता तु उपासनयोग्या नास्ति। पूर्णतः निर्गुणं यत् शुद्धं तत्त्वं तत् उपास्यं भवितुं नार्हति। तत् ज्ञेयं भवति। केवलम् अपरोक्षया विधया ज्ञेयमपि न तु बुद्ध्या इन्द्रियजन्यज्ञानेन ज्ञेयमिति नार्थः, किन्तु अपरोक्षानुभवद्वारा तत् ज्ञेयं भवति शुद्धं निर्गुणं तत्त्वम्। अतः परन्तु समीपतरवर्ति उपासनं शिवोपासनायां वयं पश्यामः। भवन्तः विचारयन्तु, शिवस्य रूपं किं? लिङ्गाकारं रूपम्। शिवस्य तु उपासनार्थं लिङ्गाकारमेव, न तु आकारः। क्वचित् क्वचित् वयम् अस्मत् भक्तेः आलम्बनापेक्षितत्वात् भगवतः तत् वैभवं चक्षुषा द्रष्टुं कदाचित् रूपकल्पनं कुर्मः, परन्तु शिवस्य स्वरूपं तु लिङ्गाकारम्। एतत् लिङ्गस्य न आदिः न मध्यं न अन्तम्। अत एव चतुर्षु दिक्षु भक्ताः तत्तत् मुखतया आराध्य प्रयोजनं कुर्वन्ति। शिवस्य ललाटे तिलकं स्थापनीयमेति चेत् गडबड् नास्ति, क्लेशः एव नास्ति। अन्येषां सर्वासां देवतानां क्लेशः। अतीव जागरूकतया भ्रूमध्ये तिलकं स्थापनीयं भवति अलङ्कारप्रक्रियायां। शिवस्य तु लिङ्गे यत्र कुत्रापि तिलकं स्थापयन्तु, यत्र कुत्रापि भस्म पातयन्तु, यत्र कुत्रापि पुष्पाणि पातयन्तु, कापि क्षतिः नास्ति। यतः न आदिः न मध्यं न अन्तम्। अनन्तस्वरूपमेव प्रकटयति लिङ्गम्। अपि च कुत्र आरम्भः इत्यपि नास्ति। यस्मात् बिन्दोः आरम्भं करोति तद् बिन्दुपर्यन्तं लिङ्गाकारो भवति।
अत एव चतुर्षु दिक्षु उपासना वर्तते। अयमपि एकः विशेषः। वस्तुतः भगवतः आविर्भावोऽपि एकस्थूणाकारतया ज्योतिर्मयस्थूणाकारतया सम्पन्न इति पौराणिकी गाथा वर्तते। यस्य अधोभागम् उपरितनभागं च अन्वेष्टुं भगवान् विष्णुः वराहरूपं स्वीकृत्य भूमौ प्रविश्य सप्तपातालपर्यन्तम् अधः कृत्वा तस्य मूलान्वेषणम् अकरोदिति अशक्तस्य सम्पन्न इति, तस्य मूलमेव न दृश्यते इति। एवम् उपरितलं द्रष्टुं हंसवाहनेन उड्डयितः भगवान् चतुर्मुख ब्रह्मा उपरिष्टात् गत्वा वस्तुतः उपरितन कोटिमपि सोऽपि न अपश्यत्। परन्तु किञ्चित् पौराणिकी गाथा वर्तते, दृष्टवान् इति कथितवान् वा इति किञ्चित् अहं स्पष्टं न वदामि, न जानामि। अनन्तरम् अत एव भगवतः शिवस्य अन्यो विशेषः, क्रोधः आगच्छति चेत् कोऽपि समीपे भवितुं नार्हति, न आगच्छति कोपः, स तु रुद्रः। क्रोधतत्त्वं भगवतः वर्तते। प्रजापतेः क्रोधादेव सम्पन्नो भगवान् रुद्रः इति वदन्ति। तदर्थमेव, नो चेत् जगत्संहारं कथं कर्तुं प्रभवति, तस्य अपेक्षित स्वभावः सः। तादृशस्वभावं विना जगत्संहारं कर्तुं न शक्नोति। तस्य तु कार्यं जगत्संहारकरणं। पुनः जगत्सृष्टि अनुकूलतां पुनः द्वितीय सृष्टि अनंतर सृष्टेः आनुकूल्यं सम्पादयितुं पुरातन जगतः संहार एव तस्य कार्यं वर्तते। अतः पंचमं शिरः कर्तितवान् इति, अत एव चतुर्मुखो ब्रह्मा जातः इति। वस्तुतः ब्रह्मणः पञ्चमुखानि आसन्, किञ्चित् असत्यम् इव उक्तवान् किञ्चित् इति भगवतः क्रोधागतः त्रिशूलेन एकं शिरः खण्डितमिति पौराणिकी गाथा वर्तते। भगवतः सोमनाथ देवालयस्य स्थाने एषा गाथा प्रसिद्धा वर्तते। परन्तु अहं किं विभावयामि, वस्तुतः इदं तत्त्वं कथं चिन्तितम् इत्युक्ते, इदानीं वयं यदा दूरतः भूमितः पश्यामः, इदानीं वैज्ञानिकसम्पत्त्या अपि वयं शिवतत्त्वं यत् अनन्तं यत् तत्त्वं तत् विभावयितुं शक्नुमः। यत् मिल्की वे इति कथयामः, नाम खगोळे यत् ज्योतिर्मण्डलं वर्तते, तत् दूरतः अस्माकं तिर्यग् रेखा सदृशं दृश्यते। वस्तुतः तिर्यक्त्वम् अस्मद्भ्रमसिद्धं, तस्य तु तिर्यक्त्वमपि न भवति, और्ध्वमपि न भवति। कुतः? दिशः न सन्ति। तत्र दिशः परिच्छेदो नास्ति इति कृत्वा तिर्यक्त्वं समरेखात्वम् इत्येतत् सर्वं भ्रमसिद्धं। वैज्ञानिकं तत्त्वमपि अङ्गीकुर्वन्ति। अस्मदादीनां बुद्धिः तावद्दूरमेव प्रभवति, अनन्तरं बुद्धेः सीमा वर्तते, सर्वस्यापि बुद्धेः सीमा वर्तते। अतः तत् ज्योतिर्मय स्तंभाकारतया परिदृश्यमान ज्योतिर्मण्डलस्य आद्यन्तभागौ न स्तः भवितुं नार्हतः, कोऽपि द्रष्टुमपि न शक्नोति। एवं खलु? इदानीं वैज्ञानिकं तत्त्वं किञ्चित् स्थूलतया कथयामि, अहं न वैज्ञानिकः। तादृशतत्त्वतया एव शिवतत्त्वं वर्तते। सः ज्योतिस्वरूपं खलु। शिवः ज्योतिर्लिङ्गरूपेण तिष्ठति इत्यस्य तात्पर्यभूतोऽर्थः एष एव। ज्योतिर्मण्डलाकारेण भगवान् वर्तते, तस्य तु न आदिः न अन्तः इति। तादृशं विशालकायं यत् तत्त्वं भगवतः, तद्विषये यदा श्रुतिरपि चकितमभिधत्ते, पुष्पदन्तोऽपि वदति अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि इति। तर्हि अस्मदादिजनैः किं वा तत्तत्त्वं व्याख्यातुं वा स्पष्टीकर्तुं वा शक्यते। तथापि स एव वस्तुतः पुष्पदन्त भगवान् एव वदति, स्वमति परिमाणावधि गृणन् महिम्नः पारन्ते परमविदुषो यद्यसदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। त्वयि गिरः अवसन्नाः, तव विषये वाक् इति तु अवसादं प्राप्नोति, न प्रवर्तते।
अवसन्ना भवति, नष्टा भवति, इत्युक्ते वाग्गम्यो भवान् न भवति। तर्हि कथं स्तुतिः कर्तव्या इत्युक्ते स्वमति परिमाणावधि गृह्णन् स्वस्य स्वस्य या मतिः तस्य यः परिमाणः, नाम कस्यचित् लघ्वी मतिः, कस्यचित् बृहती मतिः, कस्यचित् अतिबृहती मतिः, तत् मतेः वैशिष्ट्यम् अनुसृत्य किञ्चित् किञ्चित् वदामः, तावदेव। तर्हि अहमपि स्तोत्रं कर्तुं शक्नोमि इति आदौ एव क्षमाप्रार्थनां करोति। यतः अस्तोतव्ये परतत्वे स्तुत्यर्थं प्रवृत्तः सः आत्मनि अपराधं पश्यति। मया क्रियमाणं यत् स्तुतिरूपं कार्यम् इदमेव अयोग्यम्। कुतः अपरिच्छिन्नस्य भवतः तत्त्वस्य अहं स्तुत्या परिच्छेदं सम्पादयामि। एवञ्च महिम्नः न्यूनीकरणमेव मया कर्तुं शक्यते, महिम्नः उपवर्णनं कर्तुं न शक्यते इति तस्य आशयः। तथापि करोमि। किमर्थं करोमि इत्युक्ते स्वमति परिमाणावधि गृह्णन्। समुद्रस्य निकटे गच्छामः, यत् पात्रं वयं नयामः तेन पात्रेणैव जलमानेतुं शक्नुमः। समुद्रे विद्यमानं सर्वं जलमानेतुम् अस्मदादीनां शक्तिर्नास्ति। अतः अस्मत् सकाशे यत् पात्रं वर्तते, यन्मनो वर्तते, या बुद्धिर्वर्तते, तस्य यादृशं सामर्थ्यं, तादृशसामर्थ्यसिद्धं यत् स्तोत्रं, तदेव स्तोत्रं वयं कर्तुं शक्नुमः, न तु परतत्त्वस्य स्तुतिं कर्तुं वयं शक्नुमः। महिम्नस्तोत्रं तु अद्भुतं वर्तते। महिम्नः पारं ते परम् अविदिशो यज्जसदृशी स्तुतिर्ब्रह्मादीनामपि, ब्रह्मादयोऽपि असदृशीमेव स्तुतिं कर्तुं प्रभवतः, न तु सदृशीं स्तुतिं। तर्हि तदवसन्ना स्वयि गिरः तव विषये वचो व्यापार इत्येतत् दूरे भवितुमेव नार्हति। तथापि अथावाच्यः सर्वः स्वमति परिमाणावधि गृह्णन् ममाप्येष स्तोत्रे हर निरपवादः परिकरः इति तत्तत् कवयः वदन्ति। अहमद्य इदानीं किञ्चित् तादृशम् अति आद्यन्तरहितं विशालम्, इदानीं गंगावतरणम् इत्यादिकं सर्वमपि वैज्ञानिकया दृष्ट्या भगवतः जटाकलापः कीदृश तदपि अत्र वर्तते, पुष्पतन्त्रस्तोत्रे वर्तते। तर्हि तत्रैव वयम् अद्य एकस्तोत्रमेव स्वीकृत्य उपविशामः। तत् ज्योतिर्मण्डलप्रपातस्य धारणं तेन स्वजटाकलापेन कृतं वर्तते। व्योमकेशः इति वदति। यद् व्योम वयं पश्यामः तत् सर्वं व्योम परमेश्वरतत्त्वस्य केशसदृशं व्योमकेशः इति खलु तस्य नाम। तर्हि तादृशविभावनं करणीयं परमशिवस्य। एतादृश उपासना सम्पत्तिः इतरदेवतासु न दृश्यते, शास्त्रेष्वपि स्तोत्रेष्वपि न दृश्यते। अतः शिवतत्त्वं यत् अत्यन्त प्रौढं अतीव अपि च शिवः आकारे पेंटिंग्स मध्ये वा यत्र कुत्रापि भवतु निस्त्रैगुण्यतत्त्वं शिवस्य स्वं तत्त्वं वर्तते। इतर देवतासु गुणसम्पत्तिः प्रभूता दृश्यते। कृष्णो भवतु, भगवान् कृष्णो भवतु, रामो भवतु, नृसिंहो भवतु, अथवा साक्षात् श्रीमहाविष्णुः भवतु, शक्तिर्भवतु, माता दुर्गा भवतु, गुणसम्पत्तिरेव तत्र प्रधानभूता वर्तते। गुणरहित उपासनातत्त्वं निकटतमम् उपासनातत्त्वं केवलं परमशिवस्य सन्दृश्यते। अत एव निस्त्रैगुण्यमिति त्रैगुण्य रजसत्व रजस्तमो गुणातीतरूपं शिवतत्त्वम् इति भूयो भूयः कवयः वदन्ति। कालिदासः अत्यन्त लोकप्रियः कविः, महान् कविः। यस्य तु द्वितीयनाम्नः अभावात् द्वितीयाङ्गुलिः अनामिकैव जाता, अद्यापि तथैव वर्तते, कविकुलश्रेष्ठः। तेन प्रणीतेषु त्रिष्वपि नाटकेषु नान्दीश्लोकः परमशिव स्तुतिपरतया लिखितः। कदाचिदेकवारं काञ्ची कामकोटि सर्वज्ञ मूलाम्नाय सर्वज्ञपीठस्य
अष्टषष्टितमाचार्याः चन्द्रशेखरेन्द्र सरस्वती श्रीचरणाः यान् वयं शिवावतारमेव मन्यामहे ते क्वचित् उपन्यासे एतदेकवारम् प्रपञ्चितवन्तः यत् कालिदासीय नाटकस्थ नान्दीश्लोकत्रयानुसन्धानेन सर्वं सिद्ध्यति सर्वाः कामनाः सिद्ध्यन्ति सर्वाणि फलानि सिद्ध्यन्ति अन्ततो गत्वा मोक्षरूपं फलमपि सिद्ध्यति इति तैः क्वचित् सम्यक् रूपेण प्रपञ्चितं वर्तते सर्वमहम् इदानीं व्याख्यातुं न शक्नोमि परन्तु पश्यन्तु मालविकाग्निमित्रे एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यस्वयं कृत्तिवासाः कान्ता सम्मिश्रदेहोऽप्यविषयमनसां यः परस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सपस्तामसीं वृत्तिमीशः इति मालविकाग्निमित्रे नान्दी श्लोकः। एकैश्वर्यं नाम एकशब्दः नित्यवाची नित्यैश्वर्ये स्थितोऽपि नाम तस्य ऐश्वर्यम् अद्य आगतं श्वः गतम् इति नास्ति 29th and 1st इति 31st and 31st दिनाङ्कयोः भेदो नास्ति परमेश्वरस्य अस्माकं तु वर्तते बहु अतः एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यः प्रणतिम् एकवारं करोति तत्र शिवानन्दलहरी श्लोकाः अत्र एकवारं शिव इति उच्चारणमात्रेण अपि च आशुतोषः इति भगवतः अन्यदेकं दत्तम् इतराः देवताः एतादृश सरलतया तोषं न प्राप्नुवन्ति एष तु जलबिन्दुमात्रदानेनापि तुष्यति सर्वदा तोषस्वरूपी वर्तते भगवान् लघुना अपि प्रयासेन भगवन्तं वयं शिवं तु आराधयितुं शक्नुमः तं प्रीणयितुमपि शक्नुमः अपेक्षितकामनाः पूरयितुमपि शक्नुमः एतादृशम् आशुतोषः इति पदे एव अयमर्थो वर्तते प्रणतबहुफले अपि च किञ्चित् पृच्छामः बहु यच्छति भगवान् शिवः भक्तेभ्यः किं किं दत्तवान् इति एकवारं वयं लिस्टिङ्ग् कुर्मः आश्चर्यं भवति अपि च रावणचरित्रम् अत्र अनुसन्धेयं वर्तते तेन किं किं पृष्टं भगवता किं किं प्रेम्णा दत्तम् इति आत्मलिङ्गमपि दत्तं वर्तते प्रेम्णा रावणाय भगवान् परमशिवः अतः तस्य प्रणतबहुफले यः स्वयं कृत्तिवासः एतावद् ऐश्वर्यं वर्तते शिव इति अक्षरनामोच्चारणमात्रेण अस्मान् मल्टी बिलियनियर्स् अण्ड् मल्टी मिलियनियर्स् करोति परन्तु सः किं धरति इत्युक्ते कृत्तिवासः गजचर्ममात्रं धृत्वा तिष्ठति तस्य न भवनं वर्तते तस्य न परिधातुं योग्यं वस्त्रं नास्ति भोक्तुं तु हालाहलमेव वर्तते न उचितम् अन्नं विहारभूमिः न नन्दनोद्यानम् अपि तु श्मशानवाटिका वर्तते मणिकर्णिका अतः स तु वैराग्यस्य शिवतत्त्वे अन्यदेकं वैशिष्ट्यं वैराग्यं प्रधानतत्त्वं वर्तते शिवः स्वयं विरक्तः स्वयं समाधिस्थितौ सम्पन्नो वर्तते अत एव मातुः तादृशी तपस्या करणीया पतिता या तपस्या कुमारसम्भवे कालिदासेन पंचमे सर्गे उपवर्णिता तादृश समाधिस्थं भगवन्तं स्वोन्मुखीकृत्य परिणेतुं तया तादृशी तपस्या करणीया सम्पन्ना यतोहि वैराग्यञ्च तपश्च परमशिवस्य मूलतत्त्वभूतं वर्तते जगत्कल्याणार्थं पार्वती परिणयः जगत्कल्याणार्थं क्वचित् क्वचित् आनन्दताण्डवादिकं सर्वम् अस्मदादीनां जगद्रक्षार्थं न तु स्वयं तु सः समाधिस्थितावेव सर्वदा भवति अतः योगिनां विरागिणां वैराग्यवतां जनानाम् अतीव सन्निकट सेव्यः भगवान् शिवो भवति तादृश परमशिवस्य सेवनेन ईषद्रूपेण अस्मदादीनामपि किञ्चित् भक्तिवैराग्यसिद्धिः सरलतया भवति योग्या च भवति अतः शिवाराधनं करणीयम्
एकैश्वर्ये स्थितोऽपि प्रणतबहुफले यः स्वयं कृत्तिवासः कान्ता सम्मिश्र देहोऽपि अविषयमनसां यः परस्ताद्यतीनां येषां यतीनां मनस्सु यः कोऽपि विषयो नास्ति विषयाभावरूपं निर्गुण समाधिं प्राप्तवन्तः ये यतीन्द्राः अनेके मुनयः यतयः सिद्धाः अनेके वर्तन्ते वसिष्ठादयः तेषां सर्वेषामपि उत्तमकोटिकः यतिः वर्तते भगवान् शिवः परन्तु वैषम्यं किम् इत्युक्ते कान्तया सर्वदा सर्वकालम् अर्धभागं कान्तायै दत्त्वा स्वयं तया सह निवसति कान्ता सम्मिश्रदेहोः तस्य स्वरूपे एव देहे एव उमाभागः अपि अर्धांशेन वर्तते कान्ता सम्मिश्रदेहोऽपि अपि शब्दः विलक्षणः अविषयमनसां यः परस्ताद्यतीनाम् अपि च तस्य एकतः ऐश्वर्यम् ऐश्वर्य अननुरूपं वैराग्यम् ऐश्वर्यमस्ति चेत् प्रकटयितुं प्रभो इच्छन्ति सर्वे नाम कश्चित् धनी वर्तते तस्य गृहे विवाहादिकं सम्पद्यते यदा कदाचित् सम्भाव्यते यदा कदाचित् तदानीं निरतिशय वैभवेन तत् समग्रं स्वकीयं वैभवं प्रकटय्यैव सः तत् विवाहादिकं सम्पादयति न तु विरागी भूत्वा तिष्ठति इति लोके वयं पश्यामः परन्तु एषः भगवान् वर्तते अतः एकैश्वर्ये स्थितोऽपि कृत्तिवासा एव सर्वकालं तिष्ठति कान्ता सम्मिश्रदेहः सन्नपि ये मुनयः अविषयमनसो वर्तन्ते तेषामपि अगम्यो भवति तैरपि प्राप्तुं बोद्धुम् अयोग्यतत्वेन विलसति तृतीयं वैचित्र्यम् अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभृर्बिभ्रतः इदं सर्वं जगत् अष्टतत्त्वात्मकं नाम अनापुरन्तरं शाकुन्तलश्लोके एव प्रसिद्धे अष्टरूप अष्टमूर्तिः इत्यपि ईश्वरस्य एकं नाम प्रसिद्धम् इदानीं वयं महाशुतोषतत्त्वं किञ्चित् परामर्शितवन्तः अविज्ञेयं किञ्चित् तत्त्वं स्वं शुद्धतत्त्वं विचारितवन्तः अष्टमूर्तिः इत्यपि भगवतः एव विशिष्टम् एकं तत्त्वम् अष्टमूर्तितत्त्वं पुराणेषु प्रसिद्धं कालिदासस्य तु भूयो भूयः अष्टमूर्तिः इति कथयति अत एव शाकुन्तल नान्द्याम पुनः अष्टमूर्तिस्वरूपं वर्तते या सृष्टिस्रष्टुराद्या वहति विधियुतं या या च होत्री ये द्वे कालं विधत्त श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुर् सर्वभूतप्रकृतिरितियया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभैरवतु वस्ताभिरष्टाभिरीशः इति तत्र अष्टमूर्तयः नाम अष्टतत्त्वानि पृथिव्यप्तेजो वाव्याकाशरूपं पञ्चभूतानि यजमान इति षष्ठं रूपम् अनन्तरं सूर्या चन्द्रमसौ एते एव जगतः कारणसामग्री वर्तते एतादृश अष्टतत्त्वानि आधारीकृत्यैव जगत् प्रवर्तते जगद्रक्षा जगत्सृष्टिरपि भवति इदं शाकुन्तलनान्द्याम् अष्टतत्त्वं अष्टमूर्तितत्त्वं सम्यक् विस्तरेण प्रतिपादितम् अत्र तु उल्लेखं करोति अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतः इदं सर्वं जगत् स्वकीय अष्टतनुभिः अष्टशरीरैः नाम अष्टमूर्तिः इत्युक्ते शरीरं नाम इदानीं परिगणितानि यानि पञ्चभूतानि यजमानः सूर्याचन्द्रमसाविति एतानि अष्ट एतैः अष्टभिस्तत्त्वैः सकलं जगत् वहन्नपि एष ईश्वरः न अभिमानं करोति वयं किञ्चित् उपाधिं प्राप्तवन्तः चेत् बहु अभिमानं कुर्मः याः उपाधिः प्राप्तः ततः दशगुणितम् अभिमानं प्रथमं प्राप्नुमः अत एव नीचैः पतामः इति तु इत्यपि सत्यं भगवांस्तु सकलमपि जगद् बिभर्ति तथापि अहं जगदेतद् बिभर्मि इति अभिमानम् आत्मनि न करोति नाभिमानः अतः एतद् अंशत्रयं नाम सति ऐश्वर्ये वैराग्यभावना साम्यभावना समदृष्टिः सत्यपि कामादिषु प्रवृत्तौ तस्यापि धर्म प्रवणता धर्म अविरुद्धता संपादनम् एवमेव यावदपि वयम् अर्जयामः यावदपि वयम् उन्नतपुरुषत्वेन
प्रस्तुतिं प्राप्नुमः यशः प्राप्नुमः तथापि अभिमानः न करणीयः इति एतत् अस्मान् उपदिशति सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिरीश येषां मनसि तामसी वृत्तिर्वर्तते ते अत्र एतेषु त्रिषु अंशेषु विकारेण प्रवर्तन्ते विकृता भवन्ति येषां मनसि तमः प्रवृत्तिः नष्टा शुद्ध सात्विकी प्रवृत्तिर्वर्तते ते तु एतेषु त्रिषु सन्दर्भेषु योग्यरूपेण प्रवर्तन्ते इति एतदुपदेशं करोति भगवान् स्वयं शिवः इति अनन्तरं वेदान्तेषु यमाहुरेकपुरुषं व्याप्य स्थितं रोदसी यस्मिन् ईश्वर इत्यनन्यविषयः शब्दो यथार्थाक्षरः अन्तर्यश्च मुमुक्षुभिर्नियमितप्राणादिभिर्मुर्ग्यते स स्थाणुः स्थिरभक्तियोगसुलभः निःश्रेयसायास्तु वः नाम वेदान्तेषु एकपुरुषः समग्रं विश्वं व्याप्य वर्तते इति यः एकः पुरुषः एकं शुद्धचैतन्यं यत् वेदान्तेषु सर्वेष्वपि तत्तात्पर्येण प्रबोधितं वर्तते तत्तत्त्वस्वरूपभूतः भगवान् शिवः इति विक्रमोर्वशीये कथयति वेदान्तेषु यमाहुरेकपुरुषम् अद्वितीयम् एक इत्युक्ते अद्वितीयम् एकं तत्त्वम् व्याप्य स्थितं रोदसी इत्युक्ते भूम्याकाशौ व्याप्य नाम सर्वं जगद्व्याप्य स्थितं वर्तते तत् शुद्धं चैतन्यं तस्मिन्नेव ईश्वर इति अनन्यविषयः शब्दः ईश्वर इति शब्दः अन्यविषयो न भवति इति कालिदासः कथयति रघुवंशेऽपि क्वचित् कथयति महेश्वर इति क्वचित् कश्चन श्लोकः अन्य मन्ये रघुवंशे वा कुमारसम्भवे इति अनन्यगामी तव एष शब्दः इति निगदितः नाम महेश्वर इति शब्दः अन्यगामी न भवति नाम शिवं परित्यज्य परमेश्वरं परित्यज्य कुत्रापि देवतायां महेश्वर शब्दः अथवा ईश्वर शब्दः न प्रवर्तनीयः ईश्वर इत्युक्ते शिवः इति कालिदासस्य निगमनं शास्त्रसिद्धमपि तदेव पुनरपि उल्लिखति यस्मिन् ईश्वर इति अनन्यविषयः अन्यविषयो न भवति विष्णुवादिषु एष शब्दः प्रवर्तयितुं न शक्यते यथार्थाक्षरः अपि च तस्य ईश्वर इति शब्दस्य व्युत्पत्तिसिद्धः योऽप्यर्थः यावानप्यर्थः स सर्वोऽपि परमेश्वरे शिवे एव सर्वात्मना संगतं भवति इति वदति यस्य साक्षात्कारार्थम् अन्तर्यश्च मुमुक्षुभिर्नियमितप्राणादिभिर्मृग्यते नियमितप्राणादिभिः नाम अष्टांगयोगेन यमनियमासन प्राण प्रत्याहार ध्यान धारणा समाधि रूपेण अष्टांगयोगेन प्राणायामादि प्रक्रिया द्वारा समाधि स्थितिं प्राप्य यं साक्षात्कर्तुं मुनयः सर्वदा प्रवर्तन्ते मुमुक्षुभिः मोक्षमिच्छद्भिः महापुरुषैः सर्वदा प्रयत्यते सः स्थाणुः वयं आदावेव विचारितवन्तः स्थाणुः इति केवलं स्तम्भमात्रं न जगत्स्थाणुः नाम किञ्चित् अग्रे अस्माकं चिन्तनं व्यापारणीयं वर्तते यत् स्थूलाकारं यत् ज्योतिर्मण्डलं तत्र स्थिरभक्तियोगसुलभः परन्तु एषः यद्यपि एतादृश महान् वर्तते तथापि अतीव सुलभः भक्तसुलभः इत्युक्ते परमेश्वर एव तत्र शिवानन्दलहर्यां भगवत्पादाः अतिविचित्रं मार्गावर्तितपादुका पशुपते रङ्गस्य कूर्चायते इत्यादि श्लोकेषु यद्वर्णितं तत् अत्यन्त आह्लादकरम् अस्माकं भवति तत् केवलं पादरक्षैव तस्य दर्भकूर्चा समं सः भावयितुं शक्नोति केवलं परमेश्वरः एष पादरक्षां स्थापितवान् इति न चिन्तयति किन्तु दर्भकूर्चां स्थापितमिति स चिन्तयति गण्डूषेण मम जलसेचनं करोति इति न चिन्तयति परन्तु गङ्गाभिषेकं चिन्तयति सः अपि च किञ्चित् भक्षितमांसशेषमपि सः अत्यन्त दिव्य आहाररूपेण स्वीकृत्य तस्मै मोक्षमपि प्रयच्छति स्वसान्निध्यमपि कन्नप्पनायनार कृते ददाति स्वयं काळहस्ती
मन्दिरे भगवतः सान्निध्ये सहैव वर्तते भक्तः अपि। भगवान् भक्तः इति उभावपि एकत्र तत्रैव द्रष्टुं शक्यते अन्तः अन्तरालये, न तु बहिः। प्रायः बहिरेव भक्ताः भवन्ति, अन्तः गर्भालये भगवान् भवति इति प्रतीतिः। काళहस्ति मध्ये तु भगवान् कन्नप्पनायनारपि भगवता समं वर्तते। अतः भक्तस्य च भगवतश्च अभेदः अत्र स्थापितो वर्तते। तादृशं सर्वं भवन्तः अनुसंहितवन्तः एव स्युः। अतः स्थिरा भक्तिः, स्थिरश्च यः योगः, मार्गद्वयं योगमार्गेण वा भक्तिमार्गेण वा एष ईश्वरः अत्यन्त सुलभतया प्राप्तुं शक्यते। सः निःश्रेयसायास्तु वः, निःश्रेयसरूपप्रयोजनाय भवतां कृते भवतु। अत्यन्त सुन्दरं यत् रोमांटिक ड्रामा वर्तते मालविकाग्निमित्रे, अत्यन्त रोमान्स्। शाकुन्तले किञ्चित् बैलेन्स्ड्, अत्र तु बैलेन्स् अपि नास्ति, किञ्चित् उपरितलमेव गतं रोमान्स्। तथापि कालिदासः किं प्रार्थयते आदौ इत्युक्ते, कालिदासमपि एकवारं भवन्तः अवगच्छन्तु स कीदृशः इति। एकः महान् वर्तते, सोऽपि विलक्षणः पुरुषः। निःश्रेयसायास्तु वः इति, अस्माकं सर्वेषां निःश्रेयससिद्धये मालविकाग्निमित्रस्य नान्दी वर्तते इत्युक्ते, सोऽपि महाकविः कालिदासः शृङ्गारे च शान्ते च प्रवृत्तौ च निवृत्तौ च श्रेयसि च प्रेयसि च, प्रेयसि च निःश्रेयसि च, श्रेयसि च निःश्रेयसि च समदृष्टिरासीत् कालिदासः इति वयं कालिदासस्यापि गरिमाणमत्र विभावयितुं शक्नुमः। एवं रूपेण शाकुन्तलस्य तु वयं प्रसङ्गवशादेव वयं चिन्तितवन्तः। अतः कालिदासीय त्रिष्वपि नाटकेषु शिवस्तुतिः एव वर्तते। तेषु त्रिषु अपि श्लोकेषु अनुसन्धेयाः शिवतत्त्वविषयकाः अनेके विचाराः सन्ति। क्रमेण भवन्तः तस्य अनुसन्धानं कुर्वन्तु। इदानीं रघुवंशे अपि वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति पार्वती परमेश्वर सम्बन्धस्य यत् नित्यसम्बन्धस्वरूपत्वं वर्तते, अत्यन्त रमणीयतया अनितर साधारण प्रज्ञया कालिदासः उपवर्णितवान् वर्तते। प्रायः एवं रूपेण वर्णनं कालिदासस्य एव भवितुमर्हति। यद्यपि अत्यन्त लघुः अनुष्टुप् श्लोकः, तत्र वागर्थाविव सम्पृक्तौ, वागर्थाविव सम्पृक्तौ इत्यत्र बहु वर्तते विचारयितुम् अनुसन्धातुं च। नाम नित्यसम्बन्धः, वाचं विना अर्थो न भवति, अर्थः वागाश्रिते एव भवति। वाग् अर्थ इति नामद्वयेन वयं व्यवहरामः, परन्तु या एव वाक् सैवार्थः, य एव अर्थः सैव वाक्। नाम अभेददृष्ट्या अपि उभावपि द्रष्टुं शक्नुमः। इत्युक्ते भेदरूपेणापि अनुसन्धानम् अभेदे सत्यपि तादृशविलक्षणसम्बन्धः वर्तते शब्दार्थयोः। लौकिक अस्मदादीनां शब्दार्थयोरपि स एव सम्बन्धः। अतः तादृश औपम्यदानं पार्वती परमेश्वरयोः यत् कालिदासेन कृतम् अतीव सुन्दरं वर्तते। बहु व्याख्यातव्यं, बहु प्रपञ्चनीयं वर्तते। अत्र वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे। अपि च पार्वती शिवतत्त्वं जगतः मातापितृरूपेण यत्र कुत्रापि परमेश्वरस्य लिङ्गाकारं विना यदा साकारतया वयं शिल्पकलायां चित्रकलायां यत्र कुत्रापि पश्यामः, कविकृत काव्येषु वर्णनात्मकं वा अनुभवामः, तत्र दाम्पत्यस्यापि प्रतीकतया शिवतत्त्वं वयं पश्यामः। आदिदम्पती इति कथयामः। शिवपार्वत्यौ जगतः पितरौ आदिदम्पती इत्यपि, अत एव सपरिवार एव भगवान् शिवः सर्वदा सन्दृश्यते। अतः इदमपि एकं शिवतत्त्वे वैशिष्ट्यं वयं साहित्ये पश्यामः। एवं कुमारे च मेघे च वस्तुनिर्देशः। एवञ्च कालिदासेन कृतेषु 6 ग्रन्थेषु देवतास्तुत्या आरम्भः येषु 4 वर्तते, 4 अपि ईश्वरस्तुतिरेव वर्तते। अत एव भगवान् कालिदासः अतीव शिवभक्तः इति
कथयन्ति। किराते किरातार्जुनयोः युद्धानन्तरं भगवतः साक्षात्कारो यदा जातः तदानीं भारविरपि अर्जुनमुखेन शिवस्तुतिम् अतीव विलक्षणामेव करोति। संसेवन्ते दानशीला विमुक्ति संपश्यन्तो जन्म दुःखं पुमांसः यन्निस्सङ्गत्वं फलसि आनतेभ्यः तत्कारुण्यं केवलं न स्वकार्यम्। किं वदति भारविः इत्युक्ते भगवान् निस्सङ्गः, निस्त्रैगुण्यतत्त्वमेकं, निस्सङ्गतत्त्वमपि परमेश्वरे शिवे अतीव प्रकटितरूपेण वयं पश्यामः। अन्यदेवतासु एम्फसिस् तत्र नास्ति, नास्ति इति न कथ्यते। इदानीम् अन्यदेवता निन्दनं न क्रियते। सर्वत्र अहम् आदावेव उक्तवान् शुद्धचैतन्योपासनमेव वयं कुर्मः इति, किन्तु तत्तत् फलानुरूपतया कार्यानुरूपतया तेषां यत् आकारादिग्रहणं वर्तते तत्र किञ्चित् वैलक्षण्यं वर्तते। तस्मिन् वैलक्षण्ये निस्त्रैगुण्यतत्त्वं निस्सङ्गत्वतत्त्वं यत् निस्सङ्गत्वे सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मलतत्त्वम् इति भगवद्गीतायां यत् निस्सङ्गतत्त्वं सङ्गहीनतारूपं यत् तत्त्वं तत्तत्त्वं भगवती ईश्वरे वयम् अधिकं साहित्ये अनुभवामः। अत एव अत्र लिखति निस्सङ्गत्वं निस्सङ्गस्त्वं फलसि आनतेभ्यः भवद्भक्तेभ्यः फलदानं करोति भवान्। फलदानं करोति परन्तु न रागेण न वा द्वेषेण, तव तु सङ्गो नास्ति। निस्सङ्ग एव सन् सर्वं करोति। कुतः इत्युक्ते तत् कारुण्यं केवलं न स्वकार्यं, स्वकार्यमेव न। स्वकार्यत्वेन भवान् भक्ताय फलं देयम् इति स्वकार्यं चिन्तयित्वा भवान् फलं न ददाति। तथा ददाति चेत् भवान् दत्ते तस्मिन् फले सङ्गवान् भवति, रागी भवति, रागवान् भवति। परन्तु भवान् निस्सङ्गः सन् फलं ददाति इत्युक्ते कोऽर्थः इत्युक्ते सर्वेषु भक्तेषु भवतः कारुण्यमेव निरवधिकं यत् भवदीयं कारुण्यं तदेव अतिविशिष्टं वर्तते। फलानि तु स्वयम् आगच्छन्ति। प्राप्यते यदिह दूरमगत्वा यत् फलत्यपरलोकगताय तीर्थमस्ति न भवार्णव बाह्यं सार्वकामिकं हृदे भवतस्तत्। प्रायः तीर्थानि यदा काशी गंगा हरिद्वार गंगा इत्यादि तीर्थानि दूरे भवन्ति, दूरे गत्वा तत्र सेवनं करणीयं भवति। नाम काशीपर्यन्तं गत्वा यानेन वा विमानेन वा गत्वा आगत्य तीर्थं सेवनीयं भवति। अतः सर्वाणि तीर्थानि किं स्वभावानि दूरे दूरदेशं गत्वा सेवितव्यानि भवन्ति। एवमेव तानि अत्रैव फलन्ति। अपरलोकगताय परलोकगताय फलन्ति, परन्तु अपरलोकगतायापि भवान् फलति। भवान् कथमित्युक्ते भवतः भवानपि तीर्थं वर्तते, गंगासदृशं तीर्थं वर्तते सेवितुं, परन्तु भवतः भवद्रूपतीर्थसेवनार्थं क्वचिदपि गन्तव्यं नास्ति। ममैव सकाशे सर्वदा तिष्ठति भवान्। अतः प्राप्यते यत् इह दूरम् अगत्वा यत् तीर्थं प्राप्यते, यत् तीर्थम् अपरलोकगताय फलति, अपरलोकं प्रति गच्छति, स्वर्गादिरूपं गच्छति, तत्रापि भवदीय तीर्थसेवन फलम् अनुभवति सः। अपरलोकं प्रति यः गतः भवद्भक्तः सः अपि भवदीयं सेवनजन्यं फलम् अनुभवति। अपि च भवार्णव बाह्यम्, इतराणि तीर्थानि भवार्णवे संसारे यानि फलानि वर्तन्ते तानि फलानि अधिकांशतया यच्छन्ति। क्वचित् गंगादिषु स्नानेन मोक्षसिद्धिरपि वर्तते इति कथयन्ति, परन्तु प्रायः फलानि तीर्थानि सेव्यन्ते आमुष ऐहिकफलेभ्य एव। भवार्णव, परन्तु भवार्णव बाह्यं फलं किमपि तीर्थं दातुं न शक्नोति। भवांस्तु भवार्णव, भवो नाम जन्म, भवार्णवं नाम जन्मरूप संसार
संसाररूपसमुद्रः संसाररूपसमुद्रस्य बहिर्भूतं यत् मोक्षरूपं फलं दातुं भवद्रूपं तीर्थमेव शक्तं वर्तते सार्वकामिकं न केवलं मोक्षमेव ददाति सार्वकामिकमपि ददाति यस्य यस्य भक्तस्य याः याः कामनाः ताः सर्वाः अपि कामनाः भवान् पूरयति पूरयित्वापि मोक्षमपि ददाति इति विशेषः तादृशं तीर्थं भवान् वर्तते भवत्सेवनार्थं कुत्रचित् गन्तव्यं नास्ति दूरगम्यं न भवति अदूर सिद्धं भवति न रागी चेतः परमा विलासिता अभी च शिवतत्वे द्वंद्व विरूपता विलक्षणता न परस्पर विरुद्धा तत्वम् एकं कविभिः बहु विस्तरेण उपवर्ण्यते तत्र एकम् उदाहरणं वदामि न रागी चेतः परमा विलासिता भवत् मनः रागयुक्तं नास्ति भवान् विरागी वर्तते वैराग्यं वयं पूर्वमेव अनुभूतवन्तः परन्तु भवतः विलासिता ईश्वरः यदा यदा आगच्छति तदीयगणाः असङ्ख्येयगणाः बहुविधविलासैः सह ईश्वरमानयन्ति ईश्वरः एकाकी कुत्रापि न गच्छति काश्यां शिवबारात् मध्ये गच्छन्ति चेत् भवन्तः पश्यन्ति समग्र काशी एव प्रवृत्ता भवति शिवबारात् मध्ये इत्युक्ते विलासोऽपि महान् वर्तते भगवतः परमा विलासिता वधूः शरीरेऽस्ति न च अस्ति मन्मथः स्वयं प्राणिनां वधूः शरीरात् बहिः कुत्रचित् भवति कदा कदाचित् संगमो भवति संयोगो वा भवति समीपदेशस्वतापि भवति भवद्विषये तु वधूः सार्वकालिकतया त्वया सममेव वर्तते सहैव वर्तते अर्धांशरूपेण तथापि मन्मथो नास्ति मन्मथस्तु दग्ध एव न च अस्ति मन्मथः नमस्क्रिया च उषसि धातुः इति अपि च ब्रह्मादयोपि प्रातः संध्यायां सायं संध्यायामपि भवते नमस्यन्ति नम संध्यावन्दनादीनामपि उपास्यं वस्तु परमशिव एव इति ब्रह्मपदार्थस्वरूपमिति अहो निसर्गदुर्बोधमिदं तवेहितम् नाम भवदीयं स्वरूपं च चेष्टा च विलासश्च दुर्बोधं वर्तते कुतः इत्युक्ते परस्पर विरुद्धता वर्तते किञ्चित् किञ्चित् वयं बह्वेव तद्विषये अनन्तरं स्तवोत्तरीयं करिचर्म साङ्गजं ज्वलन्मणिः सारशनं महानहिः स्रगास्य पङ्क्तिः शवभस्मचन्दनं कलाहिमांशो समं च भवदीय शिरसि अत्यंत सुंदर चंद्रकला सापि प्रकाशते भवदीय स्कंधस्योपरि गजचर्म सांगजं लोम सहित गजचर्मापि शोभते उभयोः शोभा तु समाना यद्यपि इदं नीचतमं वस्तु तच्च उत्तमतमं वस्तु तथापि उभयोः समाना शोभा भवदीय कारणात् आगता बहु सुन्दरं वर्तते अनन्तरं ज्वलन्मणि सारसनं महानहिः एक सर्प एव तस्य किमुच्यते तत्र एक कटौ पुरुषैः सूत्रमेकं धार्यते अत्र एक चाटुश्लोकः वर्तते न स्मरामि केनचित् कविना किञ्चित् अत्यन्त परिहासात्मकः स्तुतिरपि भगवतः कृता नाम एकस्मिन् दिगम्बरः खलु परमेश्वरः स तु वस्त्रमपि न धरति दिगम्बरः अतः कदाचित् विष्णुः गरुडवाहनेन साक्षात् भगवन्तं शिवं सेवितुं किञ्चित् बिफोर् अपायिण्ट्मेण्ट् स्वीकृत्य काल्वा अकृत्वा आगत इति आगतश्चेत् भगवन्तं विष्णुं द्वारि आगतं श्रुत्वा वा दृष्ट्वा वा नन्दिना प्रोक्तो वा नो चेत् स्वयं दृष्ट्वा वा एष भगवान् किं कृतवान् किञ्चित् मर्यादार्थं करिचर्म धृतवान् दिगम्बरवेषेण तु अतिथिं स्वागतीकर्तुं न शक्नोति खलु तिष्ठति दिगम्बरत्वेन अतः करिचर्म तु स्थापयित्वा तस्योपरि एक रचना बेल्ट आवश्यकं खलु अतः एकं सर्पं तत्र तस्य तु सर्पमेव बेल्ट वर्तते महानहिः वासुकिः एव तस्य स बेल्ट वर्तते बेल्ट स्थापयित्वा बहिरागतः अनन्तरं कविः वदति पुरतः गरुडं दृष्ट्वा सर्पः पलायितः तर्हि किं सम्पन्नं पुनः भगवान् दिगम्बरो जातः इति तादृश शिवो मां रक्षतु इति कश्चित् कविः चाटुश्लोके क्वचित् अनुभवति एवं भगवान् शिवः सर्वथा अनेकविधतया वयं विरुद्धवेषाभरणस्य कान्तिः यद्यपि विरुद्धवेषता भवति विरुद्ध आभरणानि भवन्ति परमेश्वरस्य परन्तु परमेश्वरस्य यत् कान्तं रूपं वर्तते
सुन्दरतमं रूपं वर्तते, सौन्दर्यराशिभूतं यत् रूपं वर्तते, यद्रूपं कामयित्वा उमा अपर्णा भूत्वा तादृश तपस्यां कृत्वा यद्रूपं प्राप्तवती तत् भगवतः स्वरूपं तु कान्तमेव। यद्यपि वेशाश्च आभरणानि च विरुद्धानि वर्तन्ते इति अति सामान्य दृष्टिमाश्रित्य अति विशिष्ट दृष्टिपर्यन्तं भगवदुपासनं वयं तस्य तस्य स्तरे तस्य तस्य प्रज्ञानुरूपं तस्य तस्य भक्त्यनुरूपं वयं भगवन्तं सेवितुं शक्नुमः। स भगवान् सर्वान् अस्मान् अनुगृह्णातु। परमशिवकृपा परमशिवाराधनम् अवश्यं करणीयं। परमशिवकृपा अस्मासु सर्वदा भवतु। जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अमुम सदवकाशं मह्यं दत्तवद्भ्यः गोविन्दमहाभागेभ्यः अनन्तरं च सर्वेभ्योऽपि संस्कृतभारती कार्यकर्तृभ्यः यथोचित मदीय अभिनन्दनानि प्रकटय्य विरमामि। धन्यवादः। नमस्कारः। अन्ते सेन् रमोन् संस्कृतकेन्द्रस्य बालशिक्षणसंयोजिकां मीनाक्षी भगिनीं धन्यवादसमर्पणार्थम् आह्वयामि। नमो नमः। अद्यतनभाषणे संस्कृतकविगोचरः शिवः इत्येतं विषयम् आधारीकृत्य बहु उत्तमरीत्या अस्मान् बोधितवान् अस्ति श्रीमान् कुटुम्बशास्त्रीमहोदयः। एतादृशं काव्यास्वादनं कृत्वा अस्माकं मनः नितरां मोदते खलु। महोदयाय हार्दं कार्तज्ञ्यं सादरं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। एतस्मिन् कार्यक्रमे भागम् ऊढवद्भ्यः कार्यकर्तृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।